नमश्चण्डिकायै मार्कण्डेय उवाच ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि कामः ब्रह्मोवाच अस्ति गुह्यतमं विप्रा सर्वभूतोपकारकं देव्यस्तु कवचं पुण्यं तस्मिन्स्व महामुने प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थं पञ्चमं चन्द्रमातेति षष्ठं कात्यायनीति सप्तमं कालरात्रीति महागौरी च नवमं सिद्धिदात्री च नवदुर्गापटेति उक्तानि नामानि ब्रह्मणैव महात्मना आदिना दैवानस्तु सत्त्वमध्ये गतोरणे विषमे दुर्गमे चैव भयाता शरणगता न तेषां जायते किञ्चित् सर्वं न संकटे नापदं तस्य पश्यामि शोकदुःखभयं येषु भक्तास्मानं तेषां वृद्धि प्रदायते ये त्वां स्मरन्ति देवेशे रक्षयितान् संशया श्वेतसस्तातु चामुण्डा वाराही महिषासना ऐन्द्रीगजसमारूढा लक्ष्मी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढा सर्वाभरणभूषिता इत्येता माता सर्वा सर्वयोगसमन्विता नानाभरण सौभाग्या नानारत्नोपसेविता दृश्यन्ते रत्नारूढा देव्या क्रोधसमाकुला शङ्खं चक्रमदं शक्ति फलं च मुसलायुधं कीटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सार्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्तायुधानित्यं देवानां सहायाय नमस्ते महारौद्रे महाघोरे पराक्रमे महाबले महोत्साहे महाभयविनाशिने त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिने प्राच्यां रक्षतु मामेन्द्रे आग्नेयां दक्षिणे वरवाराहि नैऋत्यां खड्गधारिणे पटीचां वारुणी रक्षे वायव्यां मेघवाहिनी उदीच्यां पातु कौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्राह्मणी मे रक्षे दशा वैष्णवी तथा एवं दशदिशो रक्षे चामुण्डा सवाहना जया मे चाग्रता पातु विजया पातु शिरा अधिका वां वासेतु दक्षिणे च पराजिता एका मुद्योतनी रक्षे तुमामूर्ते व्यवस्थिता माला करी ललाटे च गुरुवो रक्षेति तस्मै त्रिनेत्रा प्रभु मध्ये यमघण्टा च नासिके सङ्गिनी चक्षुः मध्ये सोचयोगारवासिने कपोलो कालिका रक्षे कर्णमूले तु साङ्करे नासिकायां सुगन्धा च उत्तरे श्वेतचर्चिका अधरे चान्द्रिका जिह्वायां च सरस्वती दन्तां च कौमारे कण्ठदेशे तु चण्डिका घण्टिका च घण्टा च महामाया च तालुके कामाक्षी शिवं रक्षे वाचां मे सर्वमङ्गला देवायां भद्रकाली च कृष्णवंशे धनुर्धरे नीलग्रीवा वैकण्ठे नलिका नरकोपरि स्कन्धयो खड्गने रक्षे बाहुमे वज्रधारिणे हस्तयोर्दण्डने रक्षे अम्बिका चाङ्गुलेश्वरा यथाञ्चलेश्वरी रक्षे वृक्षो रक्षे गुणेश्वरी स्तनो रक्षे महादेवी मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नागोचराणि रक्षे पुय्यं पुय्येश्वरी तथा ऊर्ध्वा कामिका मेढं उदे महेश्वाहिनी कन्यां भगवती रक्षे जामुनी विन्ध्यवासिनी गङ्गे मामदा रक्षे
सर्वकामदायिनी गुरुवयो नारसिंहे च पादपिष्टे कृते दशे पादाङ्गुले श्रीरक्षे आगाधस्थलवासिने नगादृष्टाकराले च केशाचोर्ध्वकेशने रोमगोपेषु गोवेले प्रथमभागेश्वरेतरा रक्तमज्जावसामाच स्नानान्तवेदान्तकार्वते अन्तराणि कालरात्रे च नित्यं च मुकुटेश्वरे पद्मावती पद्मकोशे कवे चूडामणीश्वरा द्वारामुखी नखज्वाला भवेदा सर्वशक्तिषु शुक्रं प्रमाणि मे रक्षे छायं छत्रेश्वरी सदा अहंकारं मनोबुद्धि दक्षिणे सदानि प्राणापानोदान मुदानं च समानकं वज्रसा च मे रक्षे प्राणं कल्याणसोमना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनि सत्तं रजसमसेवा रक्षे नारायणी सदा आयुर्वाराये धर्मक्षुवैष्णवे यशाकीर्तिश्च लक्ष्मीश्च धनविद्या च कर्मणि गोत्रमिन्द्राणि मे रक्षे असुरी मे रक्षचण्डिके पुत्रान् रक्षे महालक्ष्मी भार्या रक्षभैरवी पान्तानां सुखदा रक्षे महालक्ष्मी महाकलीतरा राजद्वारे महालक्ष्मी विजया सर्वदा सदा रक्षाहीनं यदुष्टानं वर्जितं कवचेन तु तत्सर्वं लक्ष्मीदेवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु निरीक्षेषु ममात्मना योगेनामृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रावश्य विजया सर्वकामा यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चयं परमेश्वरमखिलं प्राप्तस्ते भूतले पुमान् निर्भयो जायते विद्या संग्रामे स्वराजिता त्रिलोके तु भवेत् पूज्यं कवचेनामृतो पुमान् इदं तु विद्याकवचं देवानामपि दुर्लभं यः पठेत् प्रेतो नित्यं त्रिसन्ध्यासंध्यामितां देवी कला वेदस्य त्रैलोक्यस्य पराजिता जीवेत् वर्षशतं साम्या अममत्यो विवर्जिता नश्यन्ति याजयः सर्वे भूता विस्फोटकालया सागरं जगं चैव पृथिवीं चाभियन्तिसम् अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूजा हेजास्येव जलसस्रोपदेशिका सहजा कुलजा माला रागिणी साकिनीतरा अंतरिक्षा घोरा रागिणीश्च महाबला ग्रहभूतदासस यक्षगन्धर्वराक्षा ब्रह्मालक्ष्मीवेदाला कूष्माण्डा भैरवादया नश्यन्ति नस्नातस्य कवचे संस्कृते मनोन्नतिर्वैराग्य तेजो वृद्धिकरं परम् यथा वर्धते सोपे वीर्ये मण्डलभूतले जपे सप्तशतीचण्डे कृत्वा तु कवचं पुरा यावत् भूमण्डले दत्ते सहस्रकानकं तावत् मेदिन्यां सन्तति पुत्रवोत्पये देहान्ते परमस्थानं यस्वरेण विदुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादका लभते परमं रूपं शिवेन सह